पञ्चमः प्रश्नः। संस्कृतभाषायाः महत्त्वं। भारतस्य अतिप्राचीना भाषा संस्कृतभाषा। संस्कृतभाषा भारतीयभाषाणां जननी। संस्कृतभाषा अतीव समृद्धा परिष्कृता च अस्ति। अतः एव एतस्याः भाषायाः नाम संस्कृतम् इति। वेदोपनिषदादयः, गीताब्रह्मसूत्रादयः, इतिहासपुराणादयः, स्मृतिशास्त्रादयः इति सर्वे संस्कृतभाषायाम् एव सन्ति। संस्कृतभाषायाः काव्यसम्पत्तिः अपि प्रसिद्धा। संस्कृतभाषा ज्ञानानां भाण्डागारम् अस्ति। यदि संस्कृतं यदा स्मरामः तदा अखण्डं भारतम् एव स्मरामः। संस्कृतस्य व्याकरणम् अपि अनुकुर्वन्ति सर्वाः भारतीयभाषाः। संस्कृततः शब्दराशिः एव स्वीकृतः अस्ति सर्वाभिः भारतीयभाषाभिः। विदेशीयभाषासु अपि संस्कृतशब्दाः श्रूयन्ते। यथा मदर् माता, ब्रदर् भ्राता, फादर् पिता इत्यादयः। तत्त्वशास्त्रम् अपि संस्कृते एव अस्ति। वैज्ञानिकसाहित्यम् अपि संस्कृते बहु अस्ति। धन्यवादः।